अथ अष्टषष्टितमः सर्गः। रामः प्रेक्ष्यतु तं रुद्रं भुवि रौद्रेण पातितं सौमित्रिं मित्रसम्पन्नमिदं वचनमब्रवीतु। ममायं नूनमर्तीषु यतमानो विहङ्गमः राक्षसेन हतः सङ्ख्ये प्राणांस्त्यक्षति दुस्त्वजान्। अतिखिन्नः शरीरेऽस्मिन् प्राणो लक्ष्मण विद्यते तथा केश्वरहीनोऽयं विक्लवः समुदीक्षते। जटायो यदि शक्नोषि वाक्यं व्याहरितुं पुनः सीतामाख्याहि भद्रं ते वधमाख्याहि चात्मनः। किं निमित्तो हरत् सीतां रावणस्तस्य किं मया अपराधं तुयं दृष्ट्वा रावणेन कृता प्रिया। कथं तश्चन्द्रसङ्काशं मुखमासीन् मनोहरं सीतया कानि चोक्तानि तस्मिन् काले द्विजोत्तमा। कथं वीर्यः कथं रूपः किं कर्मा स च राक्षसः क्व चास्य भवनं तात ब्रूहि मे परिपृच्छतः। तमुत्वीक्षाथ तेनात्मा विलपन्तमनन्तरं वाचातिसन्नया रामं जटायुरिदमब्रवीत्। कृता सा राक्षसेन्द्रेण रावणेन विहाय सा मायामास्ताय विपुलं वातदुर्दिनसङ्कुलाम्। परिश्रान्तस्य मे तातपक्षौ चित्वा स राक्षसः सीतामादाय वैदेहीं प्रयातो दक्षिणां दिशम्। उपरुड्यन्ति मे प्राणा दृष्टिर्भ्रमति राघव पश्यामि वृक्षान् सौवर्णानुसीरकृतमूर्धजान्। येन याति मुहूर्तेन सीतामादाय रावणः विप्रणष्टं धनं क्षिप्रं तत्स्वामी प्रतिपद्यते। बिन्दु नाम मुहूर्तोऽयं स च काकुत्स्थनाभुदतु। त्वत्प्रियां जानकीं कृत्वा रावणो राक्षसेश्वरः जुषवद्भिरिसं गृह्य क्षिप्रमेव विनश्यति। न च त्वया व्यथा कार्या जनकस्य सुतां प्रति वैदेह्या रंस्यसे क्षिप्रं हत्वा तं राक्षसं रणे। असम्मूढस्य गृध्रस्य रामं प्रत्यनुभाषतः आस्यात्सु स्रावरुधिरं म्रियमाणश्च सामिषं पुत्रो विस्रवसः साक्षात् भ्राता वैश्रवणस्य च इत्युक्त्वा दुर्लभान् प्राणान् मुमोच पतकेश्वरः। ब्रूहि ब्रूहीति रामस्य ब्रुवाणस्य कृताञ्जलिः त्यक्त्वा शरीरं क्रुद्रस्य जग्मुः प्राणा विहायसम्। स निक्षिप्य शिरो भूमौ प्रसाद्य शरणौ तदा विक्षिप्य च शरीरं स्वं पपात धरणीतले। तं क्रुद्रं प्रेक्ष्यतां राक्षं गतासुमचलोपमं रामस्सु बहुबिन्दुर्दुःखैर्दीनसौमित्रिमब्रवीत्। बहूनि रक्षसां वासी वर्षाणि वसता सुखम् अनेन दण्डकारण्ये विशीर्णमिह पक्षिणा अनेकवार्षिको यस्तु चिरकालसमुत्थितः सोऽयमद्य हतस्तेते कालो हि दुरतिक्रमः। पश्य लक्ष्मणगृध्रोऽयमुपकारी हतश्च मे सीतामभ्यवपन्नो वै रावणेन बलीयसा। गृध्रराज्यं परित्यज्य पितृपैतामहं मकतुं मम केतुं रयं प्राणान् मुमोच पतकेश्वरः।
सर्वत्र खलु दृश्यन्ते साधवो धर्मचारिणः शूराः शरण्याः सौमित्रे तिर्यज्ञो निगतेष्वपि सीताकरणजं दुःखं न मे संय तथा गतं यथा विनाशी क्रुद्धस्य मत्कृते च परं तपः राजा दशरथस्त्रीवान् यथा मम महायशाः पूजनीयश्च मान्यश्च तथायं पतगेश्वरः सौमित्रे हरकाष्ठानि निर्मथिष्यामि पावकं क्रुद्धराजं तिथक्ष्यामि मत्कृते निधनं गतं नाथं पतगलोकस्य चितामारोप्य राघव इमं तक्ष्यामि सौमित्रे हतं रौद्रेण रक्षसा या गतिर्यज्ञशीलानामहिताग्नेश्च या गतिः अपरावर्तिनां याच भूमिप्रदायिनां मया त्वं समनुज्ञातो गच्छ लोकाननुत्तमान् गृध्रराजमहासत्त्वं संस्कृतश्च मया व्रजा एवमुक्त्वा चितां तीर्थमारोप्य पतगेश्वरं ददाह रामो धर्मात्मा स्वबन्धुमिव दुःखितः रामोऽथ सह सौमित्रिर्वनं गत्वा सवीर्यवान् स्थूलान् हत्वा महारोही ननुतस्तारतं द्विजं रोहि मांसानि चोत्कृत्य पेशीकृत्य महायशाः शकुनाय ददौ रामो रम्ये हरितसाद्वले यत्तत्प्रेतस्य मर्त्यस्य कथयन्ति द्विजातयः तत्स्वर्गगमनं तस्य पित्र्यं रामो जजापः ततो गोदावरीं गत्वा नदीं नरवरात्मजौ उदकं चक्रतुस्तस्मै गृध्रराजाय ताबुभौ शास्त्रदृष्टेन विधिना जले गृध्राय राघवौ स्नात्वा तौ गृध्रराजाय उदकं चक्रतुस्तदा स गृध्रराजः कृतवान् यशस्करं सुदुष्करं कर्म रणे निपातितः महर्षिकल्पेन च संस्कृतस्तथा जगाम पुण्यां गतिमात्मनः शुभां कृतोदकौ तावसि पक्षिसत्तमे स्थिरां च बुद्धिं प्रणिधाय जग्मतुः प्रवेश्य सीताधिगमे ततो मनो वनं सुरेन्द्राविव विष्णुवाससौ इत्यार्षे श्रीमद्रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 68तमः सर्गः।